ग्रहनक्षत्रयोगिनी राशिरूपिणीं देवीं मन्त्रमयीं नौमि मातृकां पीठरूपिणीं। प्रणमामि महादेवीं मातृकां परमेश्वरीं कालहल्लो हलो लोलकलनाशमकारिणीं। यदक्षरैकमात्रेऽपि संसिद्धे सदधते नरः रक्षिताक्षेन्दुकन्दर्पशङ्करानलविष्णुभिः। यदक्षरशशिज्योत्स्ना मण्डितं भुवनत्रयं वन्दे सर्वेश्वरीं देवीं महाश्रीसिद्धमातृकाम्। यदक्षरमहासूत्रप्रोतमेतज्जगत्त्रयं ब्रह्माण्डादिकटाहान्तं तां वन्दे सिद्धमातृकाम्। यदेकादशमाधारं बीजं कोणत्रयोद्भवं ब्रह्माण्डादिकटाहान्तं जगदद्यापि दृश्यते। अकचादिगतोन्नद्धपयशाक्षरवर्गिणीं ज्येष्ठाङ्गबाहुपादाग्रमध्यस्वान्तर्निवासिनीं तामीकाराक्षरोद्धारां सारात् सारां परात्परां प्रणमामि महादेवीं परमानन्दरूपिणीम्। अद्यापि यस्या जानन्ति नमनागपि देवताः केयं कस्मात् केनेति स्वरूपा रूपभावना। वन्दे तामहमक्षय्यां शकाराक्षररूपिणीं देवीं कुलकलोल्लासप्रोलसन्तीं परां शिवां। वर्गानुक्रमयोगेन यस्यां मात्रष्टकं स्थितं वन्दे तामष्टवर्गोऽथ महासिद्ध्यष्टकेश्वरीं। कामपूर्णजगाराख्य श्रीपीठान्तर्निवासिनीं चतुराज्ञाघोषभूतां नौमि श्रीत्रिपुरामहम्। इति द्वादशभिः श्लोकैः स्तवनं सर्वसिद्धिकृत् देव्या सखण्डरूपाया स्तवनं तव तद्यतः। भूमौ स्खलितपादानां भूमिरेवावलम्बनं त्वयि जातापराधानां त्वमेव शरणं शिवे।